ओम श्री गणेशाय नमः। अथ श्री नारायण कवचम। राजोवाच यया गुप्ताः सहस्राक्षः शवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्यावोजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा न शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्म तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुद्रे हृद्यथोरसि मुखे शरस्यानुपूर्व्या दोमकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं दङ्लङ्गुष्टपर्वसु न्यसेद्धृदय ओंकारं विकारमनुमोदनी सकारं तु व्रोर्मध्ये ळकारं सख्यादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारं अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्वदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापदकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाषाणधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्यादो गणेभ्यो वर्णस्य पाशात् स्थलेषु मायावुर्वाम्नो यात्रिविक्रमः खेवतु विश्वरूपः दुर्गेश तव्यादिमुखादिश प्रभुः पाया नृसिंहो सूर्योत्पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः रक्षत्तसु माध्वन्यज्ञकल्पः स्वदंश्रयोनीतिधरो वराहः रामोद्रिकूटेश्वर विप्रवासे सलक्ष्मणो व्याधभर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्तयोगादधियोगनाथा पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वटु कामदेवात् जय शीर्षा मां प्रतिदेव हेलनाथ देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाभ्यादृशो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तरात् बलोगलात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कलके कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्यमेनुः नारायणः प्राणोदात्रशक्तिर्मृद्यन्दिने विष्णुरिन्द्रपाणि देवो पराहिणे मधो गृधन्वां सायं त्रिधामावतु माधवो मां दोषे हर्षिकेशोतार्धरात्रे निशीथे कोवत्पद्मनाभा श्रीवत्सधामा पररात्रि सा प्रत्युषी सुशिधरो जनार्दनः दामोदरो व्याधुनिषन्दं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रं युगान्ताल्नलतिर्मनेमि भ्रमतस्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिसैन्यमाशु कक्षं यथावात् सको हतासा गदेश निष्पर्शन विश्वलिंगे निष्पिंड प्रियासी ऊष्मान्नवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयारीं त्वं यातु दानप्रमथः प्रेतमात्रा पिशाच विप्रग्रघोरदृष्टिं दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनेरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं
मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्चरचन्द्रच्छादय दशामघोनां हरपापचक्षुषां यन्योभं भयं ग्रहेभ्यो भूत्केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो हुभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दोमयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवान् वा वस्तुतः सरसच्चयत् सत्येनानेन नः सर्वे यान्तु न समपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगा विदिक्षुदिक्षुर्मदा समन्तात् अन्तर्बहिर्भगवान् नारसिंहा प्रहाप्यं लोकभयं सुनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकं विदेश्य संजसायेन दंसतो श्रीयुतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासं स्पृशेत् सद्य साधसा सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्यो ग्रहादिभ्यो व्याघ्रादिव्यशिखरश्चित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् दयः योगधारण्या स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपति एकदा यौ चित्रथाय स्त्रीर्बिभ्रतो यत्र द्विजक्षया गगनान्यन्पतस्यद्या स विमानो ह्यवाक्षराः सा वालिखिल्यवचनादस्थीन्यादाय विस्मितां प्राची सरस्वत्यां स्नात्वा धाम सुमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वरां श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्ताः सहस्राक्षः शवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या भुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा न शत्रून् येन गुप्तो जयन्मृधे श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छ्यते नारायणाख्यं वर्म तदिहैकमनाः शृणु विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो रुद्रे हृद्यथोरसि मुखे शरस्यानुपूर्व्या दोमकारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं दङ्लङ्गुष्टपर्वसु न्यसेद्धृदय ओंकारं विकारमनुमूर्धनि सकारं तु व्रोर्मध्ये ळकारं सख्यादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिविर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्वदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापदकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाशान्तधानोष्टगुणोष्टबाहुः
जलेषु मां रक्षतमस्समूर्तिर्यादो गणेभ्यो वर्णस्य पाशात् स्थलेषु मायावुर्वां न व्यात्रिविक्रमः खेवतु विश्वरूपः दुर्गेशतव्यादिमुखादिश प्रभुः पाया नृसिंहो सूर्योत्पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः रक्षत्तसुमाद्वन्यज्ञकल्पः स्वदंष्ट्रयोनीतधरो वराः रामोद्रिकूटेश्वर विप्रवासे सलक्ष्मणो व्याधभर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगादधियोगनाथा पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवात् जय शीर्षा मां प्रतिदेव हेलनाथ देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाभ्यादृशो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तरात् बलोगलात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कलके कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्यमेनुः नारायणः प्राणोदात्र शक्तिर्मृद्यन्दने विष्णुरिन्द्रपाणि देवो पराहिणे मधोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हर्षिकेशोतार्धरात्रे निशीथे कोवत्पद्मनाभा श्रीवत्सधामा पररात्रि सा प्रत्युषी सुशिधरो जनार्दनः दामोदरो व्याधुनिषन्नं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रं युगान्ताल्नलतिर्मनेमि भ्रमतस्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिसैन्यमाशु कक्षं यथावात सकोहतासा गदेश निष्पर्शन विश्वलिंगे निष्पिंड निष्पिंडजत प्रियासी ऊष्मान्नवैनायक यक्षरक्षो भूतग्रहांश्चूर्ण चूर्णयारीन् तम यातु दान प्रमथ प्रेत मात्रा पिशाच विप्रग्रघोर दृष्टिं दरेन्द्र विद्रावे कृष्णपूरितो भीमस्वनेरे हृदयानि कंपयन् त्वं तिग्मधार शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्चरचन्द्रच्छादय दशां घोनां हरपापचक्षुषां यन्योभं भयं ग्रहेभ्यो भूत्केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्योभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संचयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दोमयः प्रभु रक्षत्तु शेषकिच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवान् वा वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु न सुमपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलङ्गाख्या दत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगा विदिक्षु दिक्षुर्मदा समन्ताद् अन्तर्बहिर्भगवान् नारसिंहः प्रहाप्यं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यनमाख्यातं वर्मनारायणात्मकम् विदेश्य संजसायेन दंसतो श्रियोतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासं स्पृशेत् सद्य साधसा सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्यो ग्रहादिभ्यो व्याघ्रादिव्यस्य करचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् दयः योगधारण्या स्वाङ्गम् जहौसा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपति एकदा यौ चित्रथाय स्त्रीर्बिभ्रतो यत्र द्विजक्षया गगनान्यन्पतस्सद्या स विमानो ह्यवाक्षराः सावालिखिल्यवचनादस्थीन्यादाय विस्मितां प्राच्य प्राची सरस्वत्यां स्नात्वा धाम सुमन्वगात् श्रीशुकोवाच
यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरां श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्ताः सहस्राक्षः शवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा न शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्म तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नहेद्भय आगते पादयोर्जानुनोरूर्वो रुद्रे हृद्यथोरसि मुखे शरस्यानुपूर्व्या दोमकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं दङ्लङ्गुष्टपर्वसु न्यसेदृदय ओंकारं विकारमनुमूर्धनि सकारं तु व्रोर्मध्ये ळकारं सख्यादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारम् अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्वदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापदकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाषाणधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्य मूर्तिर्यादो गणेभ्यो वर्णस्य पाशात् स्थलेषु मायावटुर्वाम्नो व्यात्रिविक्रमः खेवतु विश्वरूपः दुर्गेशतव्यादिमुखादिशु प्रभुः पाया नृसिंहो सूर्योत्पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः रक्षत्तसुमाद्वन्यज्ञकल्पः स्वदंश्रयोनीतधरो वराहः रामोद्रिकूटेश्वर विप्रवासे सलक्ष्मणो व्याधभर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरस्य हासात् दत्तस्तयोगादधियोगनाथा पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वटु कामदेवात् जय शीर्षा मां प्रतिदेव हेलनाथ देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाभ्यादृशो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तरात् बलोगलात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कलके कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्यमेनुः नारायणः प्राणोदात्तशक्तिर्मृद्यन्दिने विष्णुरिन्द्रपाणि देवो पराहिणे मधोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषीकेशोतार्धरात्रे निशीथे कोवत्पद्मनाभा श्रीवत्सधामा पररात्रि सा प्रत्युषी सुशिधरो जनार्दनः दामोदरो व्याधुनिषन्दं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रं युगान्ताल्नलतिर्मनेमि भ्रमतस्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिशैनिमाशु कक्षं यथावात् सको हतासा गदेश निष्पर्शन विश्वलिंगे निष्पिण्डजतप्रियासि ऊष्मान्नवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयारीं त्वं यातु दानप्रमथः प्रेतमात्रा पिशाच विप्रग्रहघोरदृष्टिं दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनेरे हृदयानि कम्पयन् त्वं त्यग्मधारा शौरारिसैन्यं
मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्चरचन्द्रच्छादय दशां घोनां हरपापचक्षुषां यन्योभं भयं ग्रहेभ्यो भूत्केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो हुभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दोमयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवान् वा वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु न सुमपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगा विदिक्षु दिक्षुर्मदा समन्ताद् अन्तर्बहिर्भगवान् नारसिंहा प्रहाप्यं लोकभयं सुनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यनमाख्यातं वर्मनारायणात्मकम् विदेश्य संजसायेन दंसतो श्रियोतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासं स्पृशेत् सद्यः साधसा सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्यो ग्रहादिभ्यो व्याघ्रादिव्यश्चिकरचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् दयः योगधारण्या स्वाङ्गम् जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपति एकदा यौ चित्रथाय स्त्रीर्बिभ्रतो यत्र द्विजक्षया गगनान्यन्पतस्यद्या स विमानो ह्यवाक्षराः सावालिखिल्यवचनादस्थीन्यादाय विस्मितां प्राची सरस्वत्यां स्नात्वा धाम सुमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधेश्वरां श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्ताः सहस्राक्षः शवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्याबुभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा न शत्रून् येन गुप्तो जयन्मृधे श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्म तदिहैकमनाः शृणु विश्वरूपवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो रुद्रे हृद्यथोरसि मुखे शरस्यानुपूर्व्या दोमकारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं दङ्लङ्गुष्टपर्वसु न्यसेद्धृदय ओंकारं विकारमनुमूर्धनि सकारं तु व्रोर्मध्ये ळकारं सख्यादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारं अस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्वदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापदकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाशान्तधानोष्टगुणोष्टबाहुः
जलेषु मां रक्षतमस्य मूर्तिर्यादो गणेभ्यो वर्णस्य पाशात् स्थलेषु मायावुर्वाम्नो व्यात्रिविक्रमः खेवतु विश्वरूपः दुर्गेशटव्यादिमुखादिश प्रभुः पाया नृसिंहो सूर्योत्पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्नपतंश गर्भाः रक्षत्तसु माध्वन्यज्ञकल्पः स्वदंश्रयोनीतधरो वराहः रामोद्रिकूटेश्वर विप्रवासे सलक्ष्मणो व्याधभर्ताग्रजोष्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगादधियोगनाथा पायाद्गुणेशा कपिलः कर्मबन्धात् सनत्कुमारो वटु कामदेवात् जय शीर्षा मां प्रतिदेव हेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाभ्यादृशो निर्जितात्मा यज्ञस्य लोगादवताज्जनान्तरात् बलोगलात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कलके कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गरया प्रातरभ्यात् गोविन्द आसङ्गवमात्यमेनुः नारायणः प्राणोदात्र शक्तिर्मृद्यन्दने विष्णुरिन्द्रपाणि देवो पराहिणे मधोग्रधन्वां सायं त्रिधामावतु माधवो मां दोषे हर्षिकेशोतार्धरात्रे निशीथे कोवत्पद्मनाभा श्रीवत्सधामा पररात्रि सा प्रत्युषी सुशिधरो जनार्दनः दामोदरो व्याधुनिषन्नं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रं युगान्ताल्नर्तमिनेमि भ्रमतस्समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिशैनिमाशु कक्षं यथावात् सकोहतासा गदेशनिस्पर्शन विश्वलिङ्गे निष्पिण्डजतप्रियासि कूष्मान्नवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयारीन् त्वं यातु दानप्रमथः प्रेतमात्रा पिशाच विप्रग्रघोरदृष्टिं दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनेरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्चरचन्द्रच्छादय दशामघोनां हरपापचक्षुषां यन्योभं भयं ग्रहेभ्यो भूत्केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्योभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दोमयः प्रभु रक्षतु शेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवान् वा वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु न सुमपद्रवाः यथैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगा विदिक्षुदिक्षुर्मदा समन्ताद् अन्तर्बहिर्भगवान् नारसिंहः प्रहाप्यं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यनमाख्यातं वर्मनारायणात्मकम् विदेश्य संजसायेन दंसतो श्रीयुतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासं स्पृशेत् सद्य साधसा सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्यो ग्रहादिभ्यो व्याघ्रादिव्यस्य करचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् दयः योगधारण्या स्वाङ्गं जहौषा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपति एकदा यौ चित्रथाय स्त्रीर्बिभ्रतो यत्र द्विजक्षया गगनान्यन्पतस्सद्या स विमानो ह्यवाक्षराः सा वालिखिल्यवचनादस्थीन्यादाय विस्मितां प्राच्य सरस्वत्यां स्नात्वा धाम सुमन्वगात् श्रीशुकोवाच
यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मृधेश्वराम् श्रीनारायणार्पणमस्तु। राजोवाच यया गुप्ताः सहस्राक्षः शवाहान् नृपुसैनिकान् क्रीडिन्यो विनिर्जित्य त्रिलोक्याभुजे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथा न शत्रून् येन गुप्तो जयन्मृधे। श्रीशुकोवाच व्रतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्म तदिहैकमनाः शृणु। विश्वरूपोवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखा कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्नह्येद्भय आगते पादयोर्जानुनोरूर्वो रुद्रे हृद्यथोरसि मुखे शरस्यानुपूर्व्या दोमकारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं तथा कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तं दङ्लङ्गुष्टपर्वसु न्यसेद्धृदय ओंकारं विकारमनुमूर्धनि सकारं तु व्रोर्मध्ये ळकारं सख्यादिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं फणन्तं तत्सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्वदद्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मापदकेन्द्रपृष्ठे दरारिचर्मासि गदेषु चापा पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतमस्समूर्तिर्यादो गणेभ्यो वर्णस्य पाशात् स्थलेषु मायावुर्वाम्नो व्यात्रिविक्रमः खेवतु विश्वरूपः दुर्गेशतव्यादिमुखादिश प्रभुः पाया नृसिंहो सूर्योत्पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुन्न पतंश गर्भाः रक्षत्तसुमाद्वन्यज्ञकल्पः स्वदंस्त्रयोनीतधरो वराहः रामोद्रिकूटेश्वर विप्रवासे सलक्ष्मणो व्याधभर्ताग्रजोष्मान् मामुग्रधर्मादखलात् प्रमादान् नारायणः पातु नरश्च हासात् दत्तस्तयोगादधियोगनाथा पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वटु कामदेवात् जय शीर्षा मां प्रतिदेव हेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाभ्यादृशो निर्जितात्मा यज्ञश्च लोगादवताज्जनान्तरात् बलोगलात् क्रोधवसादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कलके कले कालमलात् प्रपातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्द आसङ्गवमात्यमेनुः नारायणः प्राणोदात्र शक्तिर्मध्यन्दिने विष्णुरिन्द्रपाणि देवो पराहिणे मधोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हर्षिकेशोतार्धरात्रे निशीथे कोवत्पद्मनाभा श्रीवत्सधामा पररात्रि सा प्रत्युषी सुशिधरो जनार्दनः दामोदरो व्याधुनिषन्नं प्रभाते विश्वेश्वर भगवान् कालमूर्तिः चक्रं युगान्ताल्नलतिर्मनेमि भ्रमतः समन्तात् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धिशैनिमाशु कक्षं यथावात् सकोहतासा गदेश निष्पर्शन विश्वलिंगे निष्पिण्डजतप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहांश्चूर्णयारीन् त्वं यातु दानप्रमथः प्रेतमात्रा पिशाच विप्रग्रघोरदृष्टिं दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनेरे हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यं
मीशं प्रयुक्तो मम छिन्दि छिन्दि चक्षुंसि चर्मञ्चरचन्द्रच्छादय दशाम घोनां हरपापचक्षुषां यन्योभं भयं ग्रहेभ्यो भूत्केतुभ्यो नभ्य एव च सरीसृपेभ्यो दंष्ट्रेभ्यो भूतेभ्यो हुभ्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संचयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तो वश्छन्दोमयः प्रभु रक्षत्तु शेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधारिणः बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवान् वा वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु न सुमपद्रवाः यतैकात्मानुभावानां विकल्परहिता स्वयं भूषणायुधलङ्गाख्या दत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगा विदिक्षुदिक्षुर्मदा समन्ताद् अन्तर्बहिर्भगवान् नारसिंहा प्रहाप्यं लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः मघवन्यदमाख्यातं वर्मनारायणात्मकम् विदेश्य संजसायेन दंसतो श्रीयुतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा परावासं स्पृशेत् सद्य साधसा सा विमुच्यते न कुतश्चित् भयं तस्या विद्यां धारयतो भवेत् राजदस्यो ग्रहादिभ्यो व्याघ्रादिव्यस्य करचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् दजः योगधारण्या स्वाङ्गम् जहौसा मरुधन्वनि तस्योपरि विमानेन गन्धर्वपति एकदा यौ चित्रथाय स्त्रीर्बिभ्रतो यत्र द्विजक्षया गगनान्यन्ततः सद्या स विमानो ह्यवाक्षराः सावालिखिल्यवचनादस्थीन्यादाय विस्मितां प्राच्य सरस्वत्यां स्नात्वा धाम सुमन्वगात् श्रीशुकोवाच यैदं शृणुयात् काले यो धारयति चाद्रतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्युतक्रतुः त्रैलोक्यलक्ष्मीं भुजे विनिर्जित्य मर्धेश्वरां श्रीनारायणार्पणमस्तु।